हरिः ओं नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 18 दिनम्। इदानीं कार्यं किम्? आदेशकार्यम्। अतः इकः स्थाने यन् भवति इति तत्र अर्थः। अत्र इक्वर्णाः इदानीं कति सन्ति? षष्टिः इक्वर्णाः, यन् वर्णाः 4 सन्ति। इदानीं प्रश्नः स्यात्, अत्र कः यण् वर्णः कस्य इक्वर्णस्य आदेशः भवति इति प्रश्नः स्यात्। इदानीं षष्टिः इक्वर्णाः, 4 यन् वर्णाः सन्ति। अत्र कस्य इक्वर्णस्य कः यन् वर्णः आदेशः? अत्र इकारस्य यकारः वा, इकारस्य वकारः वा, इकारस्य रेफः वा, इकारस्य लकारः वा इति कथं वयं जानीमः? अत्र क्रमशः कर्तुं शक्नुमः वा? इकारस्य यकारः, उकारस्य वकारः, ऋकारस्य लकारः, रेफः तथा। अतः कथं वयं ज्ञास्यामः कस्य वर्णस्य, कस्य स्थानिनः कः आदेशः भवति इति वयं कथं जानीमः इति पृच्छामश्चेत्, अत्र एकं चिन्तयन्तु। यदि एकः एव स्थानी भवति, उदाहरणं ह्रस्व इकारः एकः एव भवति इति चिन्तयामः। अत्र इकारस्य भेदाः न सन्ति इति चिन्तयामः। एकः एव, 18 भेदाः न सन्ति, एकः एव इकारः अस्ति, एकः एव यकारः अस्ति इति स्वीकुर्मः। तदानीम् अयं प्रश्नः न आयाति। अत्र इकारस्य स्थाने साक्षात् यकारः भवति। परन्तु इदानीं षष्टिः इकाराः इक्वर्णाः तथा 4 यन् वर्णाः सन्ति इति कारणेन अत्र समानता नास्ति। Even we cannot take 1:1 also we cannot take. The number is different. Okay, so कथं वयं तत् स्वीकर्तुं शक्नुमः? कथम् अत्र परिशीलनं किम् अस्ति इति चेत्, तत्र इदानीं तत्र अन्यस्य एकस्य परिभाषासूत्रस्य आवश्यकता भवति। अतः इदानीं वयम् इतोपि एकं परिभाषासूत्रं वयं पठामः। तत् सूत्रं किम्? स्थाने अन्तरतमः इति। स्थाने अन्तरतमः इति पृथक् सूत्रमस्ति। तदेकवारं वयं पठामः। इदानीं स्थाने अन्तरतमः इत्यनेन तत्र स्थाने अन्तरतमः तत्र पदद्वयं वर्तते। स्थाने इति सप्तमी एकवचनम्, अन्तरतमः इति प्रथमा एकवचनं। पुनः षष्ठिस्थाने योग इत्यस्मात् षष्ठी तथा स्थाने एवं पदद्वयं पुनः अनुवर्तते। अत्र एतत् सूत्रं परिभाषासूत्रमस्ति। अनुवृत्तिसहितं किं भवति इति चेत् षष्ठिस्थाने स्थाने अन्तरतमः एवं सम्पूर्णसूत्रं भवति। मया अत्र षष्ठिस्थाने इति न लिखितम्, अत्र अनुवृत्तिमपि अत्र लिखन्तु। षष्ठिस्थाने स्थाने अन्तरतमः इति सम्पूर्णं सूत्रम् आयाति। इदानीं प्रतिपदमर्थं पश्यामः। अत्र अन्तरतमः इत्यत्र अन्तरशब्दस्य कः अर्थः? तत्र अन्तरशब्दस्य यद्यपि बहवः अर्थाः भवन्ति, अत्र अस्माभिः स्वीकृतः अर्थः सादृश्यम् इति अर्थः अस्माभिः स्वीकृतः। अत्र अन्तरः इत्यनेन सदृशः इति अर्थः। अत्र अन्तरतमः इत्यनेन तमप्रत्ययेन तत्र अतिशयतः अर्थः तत्र बोध्यते। अतः अतिशयितः अन्तरः इति अन्तरतमः इत्युक्ते सदृशतमः। सदृशः इत्युक्ते साम्यं, यत्र समानता दृश्यते। पुनः अतिशयेन यत्र समानता दृश्यते तत्तु अन्तरतमः अथवा सदृशतमः इति अर्थः। It's sadrisha is similar. Antratama or sadrishatama is very similar. It's very closely matching, or highest matching, or highest closest match. So tatha artha bhavati antaratamaः. इदानीम् अग्रे स्थाने इत्यस्य कः अर्थः? इदानीं कथं सादृशम् इति कीदृशम्, अथवा केन सादृशं भवति? उदाहरणम् उभयोः वयं समानतां पश्यामः, तत्र तुल्यतां कर्तुं वयम् इच्छामः। तर्हि केन आधारेण
तत्र सादृश्यम् अथवा तोलना भवितुम् अर्हति। अत्र वर्णाः इत्युक्ते तत्र विभिन्नाः गुणाः विभिन्नाः धर्माः भवन्ति वर्णानां, केन आधारेण तत्र तोलना करणीया इति चेत् स्थाने इत्यनेन ज्ञायते। यत्र अनेकविधमान्तर्यं तत्र स्थानतः आन्तर्यं बलीयः। यत्र अत्र वर्णयोः अत्र शास्त्रे अन्तरतमः इत्यनेन वर्णयोः एव सादृश्यम् अत्र उच्यते। तत्र वर्णानाम् अनेके धर्माः भवन्ति, तत्र स्थानम् इत्यपि एकं तत्र विशिष्टः धर्मः भवति। अत्र स्थाने इत्यनेन स्थानम् आधारीकृत्य अत्र एषा तोलना करणीया इति तत्र अर्थः गम्यते। अतः यत्र अनेकविधमान्तर्यं तत्र स्थानतः आन्तर्यं बलीयः इति तत्र अर्थः। इदानीं प्रायशः अस्माकं बुद्धौ एषः प्रश्नः उदेति यथा स्थानं विहाय अन्ये के धर्माः सन्ति वर्णानाम् इति पृच्छामश्चेत् अत्र आन्तर्यविधाः चतुर्धा भवन्ति। यथा स्थानार्थगुणप्रमाणानि एवं स्थानम् अर्थः गुणः प्रमाणम् एवं चतुर्धा तत्र तोलनं कर्तुं शक्यते। अत्र स्थाने इत्यत्र स्थानशब्देन तत्र स्थानमाधारीकृत्य अत्र सादृश्यं वयं पश्यामः इति अर्थः। तत्र अर्थः इत्युक्ते द्वयोः वर्णयोः अर्थः प्रायशः न भवति, परन्तु अन्यत्र शास्त्रे यदि शब्दप्रयोगः भवति तत्र अर्थः अपि अस्य शब्दस्य अयमर्थः तस्य शब्दस्य अयमर्थः, इदानीम् अनयोः सादृश्यं वर्तते वा न वा, अत्र अनयोः अर्थः समानः अस्ति वा न वा, तत्र तथा यत्र पश्यामः तत्र अर्थतः तत्र साम्यं वयं पश्यामः। तद्वदेव गुणः तद्वदेव प्रमाणम्। इदानीं तत्सर्वम् इदानीं त्यजामः। अतः चतुर्विध आन्तर्यं तत्र भवितुम् अर्हति। स्थानम् अर्थः गुणः प्रमाणमिति तेषु अनेन सूत्रेण स्थानतः आन्तर्यमेव स्थानेन तत्र सदृशं वयं सदृशः अस्माभिः दृश्यते, तद्वयं पश्यामः। इदानीम् अत्र पश्यन्तु, षष्ठीस्थाने योगा इत्यस्मात् सूत्रात् पुनः स्थाने इति पुनः पदम् अत्र अनुवर्तते, तदेव समानं पदं पुनः अनुवर्तते। अत्र अस्य पदस्य कः अर्थः इत्युक्ते स्थानप्रसङ्गे इति अर्थः। इत्युक्ते यत्र यत्र षष्ठीस्थाने योगा इत्यनेन स्थानप्रसङ्गः यत्र यत्र भवति तत्र यदा वयं सादृश्यं द्रष्टुमिच्छामः तदानीं स्थानेन सदृशतमः वर्णः अस्माभिः स्वीकरणीयः इति तत्र अर्थः। सो एतदिदानीम् अवगच्छन्ति इति मन्ये। अतः स्थानशब्दस्य स्थाने इति शब्दद्वयं वर्तते। एकत्र अनेकविध आन्तर्येषु स्थानतः आन्तर्यं दृश्यते इति तत्र प्रथम स्थाने शब्दस्य अर्थः। द्वितीयस्य स्थाने शब्दस्य कः अर्थः इति चेत् स्थानप्रसङ्गे इति तत्र अर्थः। अस्तु, इदानीं किम् अवगन्तुं शक्नुमः? अत्र पश्यन्तु, इकारस्य 18 भेदाः, उकारस्य 18 भेदाः, ऋकारस्य 30, लकारस्य 30 भेदाः, आहत्य षष्टिः भेदाः वर्णाः तत्र भवन्ति। अत्र 4 एव आदेशाः भवन्ति। अत्र कः आदेशः भवितुम् अर्हति इति चेत् अत्र एकोऽपि वर्णः भवति। उदाहरणम् इकारं स्वीकुर्मः। इकारेण सदृशतमः वर्णः येषु कः वर्णः अस्ति? यकारः वा वकारः वा रेफः वा लकारः वा इति चेत् स्थानेन सदृशतमः वर्णः
इति चेत् इकारस्य तालु इति स्थानं तथा एकारस्य तालु इति स्थानं वकारस्य दन्तोष्टं रेफस्य मूर्धा लकारस्य पुनः दन्त एवं स्थानानि भवन्ति। तत्र एकारस्य तालुस्थानम् इकारस्य तालुस्थानम् अत्र स्थानसाम्यं वर्तते इति कारणेन अत्र अन्येषां वर्णानां स्थानं समानं नास्ति। यकारस्य एव स्थानं तालु तथा इकारस्य स्थानं तालु इत्यनेन स्थानसाम्यं वर्तते इति कारणेन इकारस्य यकारः आदेशः भवति इति तत्र निर्णयः भवति। एवं तत्र नियमः क्रियते अनेन सूत्रेण स्थाने अन्तरतमः इत्यनेन। तद्वदेव इकारस्य 18 भेदाः सन्ति खलु। उदाहरणं दीर्घ इकारं स्वीकुर्मः। दीर्घ इकारस्य अपि स्थानं तालु यकारस्य अपि स्थानं तालु अतः दीर्घ इकारस्य अपि यकारः आदेशः भवति। पुनः प्लुत इकारस्य अपि तद्वदेव उदात्त अनुदात्त सुरित ईकाराणामपि तादृशमेव भवति। तद्वदेव पुनः अनुनासिक इकारः पुनः निरनुनासिक इकारः पुनः द्वयोः अपि पुनः यकारः एव आदेशः भवति। यतः 18 इकाराणाम् इवर्णानामपि स्थानं समानं तालु अतः सर्वेषामपि यकारः एव आदेशः भवति। अस्तु, बलीयः इत्यस्य कः अर्थः? आन्तर्यं बलीयः। बलीयः इत्युक्ते इट् इस् स्ट्राङ्गर् आर् पवर्फुल् तथा अर्थः। अस्तु, इदानीं तद्वदेव उकारस्य 18 भेदाः पुनः तेषां सर्वेषामपि वकारः एव आदेशः भवति। अनन्तरं ऋकारस्य रेफः लकारस्य लकारः एवम् आदेशाः भवन्ति। अतः अत्र उकारस्य अकारादेशः यतः किमर्थम् इत्युक्ते अत्र ओष्ठः इति लेखनीयः आसीत्। ऐ मेड् ए मिस्टेक्, इट् इस् नाट् कण्ठ, इट् इस् ओष्ठ। अनन्तरं ऋकारस्य रेपः आदेशः यतः उभयोः स्थानमपि मूर्धा। अनन्तरं लकारस्य लकारादेशः यतः उभयोः स्थानमपि दन्ताः। एवं वयम् इदानीम् अवगन्तुं शक्नुमः। अग्रे अतः किं ज्ञायते? एते इक्वर्णाः सन्ति, 6 इक्वर्णाः। तत्र सर्वेषाम् इकाराणामपि यकारः आदेशः भवति, सर्वेषाम् उकाराणामपि वकारः, सर्वेषां ऋकाराणामपि रेपः, सर्वेषां लकाराणामपि लकारः आदेशाः भवन्ति। कदा भवति? अच्वर्णे परे। यदा अच्वर्णः एनी अच्वर्ण, it may not be the direct varnas, it can be any of its savarna varnas also, of anyone out of 132 if they are present after this, then yavarala ete varnaः आदेशाः भवन्ति। अस्तु, धन्यवादः। वयम् अग्रिमकक्षायां मिलिष्यामः।